ओं अस्य श्री वासुदेव मंत्रस्य वेदव्यास ऋषिः अनुष्टुप छन्दः श्रीकृष्ण देवता क्षीरवासादने विनियोगः ओं वासुदेवाय नमः इति वीक्ष्य ओं वासुदेवाय विद्महे विश्वप्रियाय धीमहि तन्नो विष्णुः प्रचोदयात् ओं वासुदेवाय विद्महे विश्वप्रियाय धीमहि तन्नो विष्णुः प्रचोदयात् ओं आप्यायस इति मन्त्रस्य गौतम ऋषिः गायत्री छन्दः सोमात्मकोपयो क्षीराभिमन्त्रणे ओं आप्यायसो समेतु ते विश्वतः समविष्णं भवावाजथ संगते ओं अलक्ष्मी हरणं नित्यं सौभाग्यस्य विवर्धनम् क्षीरं मङ्गल्यदं शुभ्र मतः सन्ते प्रजाच्छ मे ओं अस्य श्रीशङ्करशरण मन्त्रस्य शेष ऋषिः दधि आसादने विनियोगः ओं अंग शङ्करशनाय नमः इति वीक्ष्य ओं शङ्करशनाय विद्महे रुद्रबीजाय धीमहि तन्नो विष्णु प्रचोदयात् ओं शङ्करशनाय विद्महे रुद्रबीजाय धीमहि तन्नो विष्णु प्रचोदयात् ओं शङ्करशनाय विद्महे रुद्रबीजाय धीमहि तन्नो विष्णुः प्रचोदयात् ओं दधिक्रावण इत्यस्य मन्त्रस्य दधिक्रावा ऋषिः अनुष्टुप छन्दः सुरभ्युत्पन्न दधिदेवता ओं दधिक्रावणकारी संजिष्टोरस्य शवाजिनः सुरभिनमुखाकरदप्रणयङ्घोषितारिषत् ओं धेनुदुग्धा समुद्भूतं सर्वजना शुद्धं सर्वजनप्रियं दधि मङ्गलमायुष्य मतः सन्तिं प्रजाच्छ मे।